सुप्रभातम्। सर्वकारीय उन्नीत उच्च विद्यालये बड़पड़ायां नवमी कक्षायां कारक प्रकरणे संस्कृत कालांशे भवतां सर्वेषां कृते हार्दं स्वागतम्। किं नाम कारकम्? क्रियायाः सर्वविध तत्त्वं येन अवबुध्यते येन अवगम्यते तत् कारकम्। क्रियार समस्त विषय आमे जहा द्वारा आकलन करिपारु ताकू कारक कुहाଯାଏ। संस्कृत भाषायां अथवा अन्यासु अपि भाषासु कारकं षड्विधं भवति। कारकाणि षट् भवन्ति। कर्ता कर्म च करणं संप्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षट्। अत्र कर्तृकारकं कर्तृकारके प्रथमा विभक्ति, कर्मकारकं कर्मकारके द्वितीया विभक्ति, करणकारकं करणकारके तृतीया विभक्ति, संप्रदानकारकं संप्रदानकारके चतुर्थी विभक्ति, अपादानकारकं अपादानकारके पंचमी विभक्ति एवं च अधिकरणकारकं अधिकरणकारके सप्तमी विभक्ति भवति। एतानि सर्वाणि अपि कारकाणि क्रियापदेन सह संश्लिष्टानि भवन्ति। केवलं संबंधपदस्य क्रियायाः सह संपर्कः न भवति, संबंधपदस्य कर्तृपदेन सह संबन्धः भवति। अतः संबन्धस्य क्रियाभावः